ஸ்ரீ குருபியோ நமக. அனைவருக்கும் நமஸ்காரம். தற்போது ஆஷாட நவராத்திரி நடந்து கொண்டிருக்கிறது. இன்று ஸ்கந்த பஞ்சமி, சமி கௌரி விரதம் மற்றும் அபூர்வமான ஞாயிற்றுக்கிழமையும் ஹஸ்த நட்சத்திரமும் இணைந்த அற்புத நாளான ஆதித்ய ஹஸ்தம். நினைத்த காரியங்கள் கைகூட சில நாட்கள், நட்சத்திரங்கள் மற்றும் சில திதிகள் நமது முன்னோர்களால் சிறப்பித்து சொல்லப்பட்டுள்ளது. அதில் ஒன்று ஞாயிற்றுக்கிழமையும் ஹஸ்தமும் இணைந்த ஆதித்ய ஹஸ்தம். வேண்டுதல்கள் கைகூடி வர சொல்லப்பட்டுள்ள அபூர்வ நாட்களில் ஒன்று இது. இன்று செய்யும் பூஜை, பாராயணம், தான தர்மம் மற்றும் நற்காரியங்களால் தோஷங்கள் விலகும், அளவற்ற நற்பலன்கள் கிடைக்கும், வேண்டுதல்கள் கைகூடி வர வழிவகுக்கும் என்பதாக சொல்லப்படுகிறது. அடுத்து இன்று கந்த சஷ்டிக்கு இணையாக கருதப்படும் குழந்தை பேர் அருளும், கஷ்டங்கள் நிவர்த்தி செய்யும் குமார சஷ்டி தினம். ஆஷாட சுக்லபக்ஷ சஷ்டி மற்றும் கார்த்திக சுக்ல சஷ்டி குமார சஷ்டியாக அனுஷ்டிக்கப்படுகிறது. இந்த தினத்தில் அனைவரும் பாராயணம் செய்ய வேண்டிய ஸ்ரீமத் ராமாயணம் பாலகாண்டத்தில் உள்ள ஸ்கந்தோத்பத்தி பார்க்கலாம். மற்றும் அபூர்வமான ஆதித்ய ஹஸ்தம் தினத்தில் பாபங்கள், தோஷங்கள், சத்ரு பயம், வறுமை, தரித்திரம் என அனைத்தையும் போக்கி மங்களங்கள் கொடுக்கும் ஆதித்ய ஹிருதயம் சொல்லலாம். இன்று சமி கௌரி விரதம் மற்றும் ஆஷாட நவராத்திரி ஒட்டி தேவி நவரத்ன மாளிகா சொல்லலாம். இது சொல்பவர் கேட்பவரது கஷ்டங்கள் விளக்கும், சம்பத்துக்கள் அருளும். நாம ஸ்தோத்திரத்தை பார்க்கலாம். ஸ்கந்தோத்பத்தி ராமாயணம் பாலகாண்டம். तप्यमाने तपो देवे देवा सर्षिगणाः पुरा सेनापतिमभीप्सन्तः पितामहमुपागमन्। ततो ब्रुवन् सुरा सर्वे भगवन्तं पितामहं प्रणिपत्य शुभं वाक्यं सेन्द्रासाग्निपुरोगमाः। यो नः सेनापतिर्देव दत्तो भगवता पुरा तपः परममास्ताय तप्यते स्म सहोमया। यदत्रानन्तरं कार्यं लोकानां हितकाम्यया संविदत्स्व विधानज्ञ त्वं हि नः परमां गतिः। देवतानां वचः श्रुत्वा सर्वलोकपितामहः सान्त्वयन् मधुरैर्वाक्यैस्त्रिदशानिदमब्रवीत्। शैलपुत्र्या यदुक्तं तन्नः प्रजा सन्तु पत्निषु तस्या वचनमक्लिष्टं सत्यमेव न संशयः। इयमाकाशगा गङ्गा यस्यां पुत्रं हुताशनः जनयिष्यति देवानां सेनापतिमरिन्दमम्। ज्येष्ठा शैलेन्द्रदुहिता मानयिष्यति तत्सुतम् उमायास्तद्बहुमतं भविष्यति न संशयः। तच्छ्रुत्वा वचनं तस्य कृतार्था रघुनन्दन प्रणिपत्य सुरा सर्वे पितामहमपूजयन्। ते गत्वा पर्वतं राम कैलासं धातुमण्डितम् अग्निं नियोजयामासुः पुत्रार्थं सर्वदेवताः। देवकार्यमिदं देव संविदत्स्व हुताशन शैलपुत्र्यां महातेजो गङ्गायां तेज उत्सृज। देवतानां प्रतिज्ञाय गङ्गामभ्येत्य पावकः गर्भं धारय वै देवी देवतानामिदं प्रियम्। अग्नेस्तु वचनं श्रुत्वा दिव्यं रूपमधारयत् दृष्ट्वा तन्महिमानां स समन्तादवकीर्यत। समन्ततस्तदा देवीमभ्यषिञ्चत पावकः सर्वस्रोतांसि पूर्णानि गङ्गाया रघुनन्दन। तमुवाच ततो गङ्गा सर्वदेव पुरोगमम् अशक्ताधारणे देव तव तेजः समुद्गतम् दह्यमानाग्निना तेन सम्प्रव्यथितचेतना। अथाब्रवीदिदं गङ्गां सर्वदेव हुताशनः इह हैमवते पादे गर्भोऽयं सन्निवेश्यताम्। श्रुत्वा त्वग्निवचो गङ्गा तं गर्भमतिभास्वरम् उत्ससर्ज महातेजा स्रोतोभ्यो हि तदा नग। यदस्या निर्गतं तस्मात् तप्त जाम्बूनदप्रभं काञ्चनं धरणीं प्राप्तं हिरण्यममलं शुभं ताम्रं कार्ष्णायसं चैव तैक्ष्ण्यदेवाभ्यजायत। मलं तस्या भवत्तत्र त्रपुसीसकमेव च तदेतद्धरणीं प्राप्य नानाधातुरवर्धत। निक्षिप्तमात्रे गर्भे तु तेजोभिरभिरञ्जितं सर्वं पर्वतसन्नद्धं। सौवर्णमभवद्वनं जातरूपमिति ख्यातं तदा प्रभृति राघव। सुवर्णं पुरुषव्याघ्र हुताशनसमप्रभं तृणवृक्षलता गुल्मं सर्वं भवति काञ्चनं। तं कुमारं ततो जातं सेन्द्रा सह मरुद्गणाः क्षीरसम्भावनार्थाय कृत्तिका समयोजयन्। ताक्षीरं जातमात्रस्य कृत्वा समयमुत्तमं ददुः पुत्रोऽयमस्माकं सर्वासामिति निश्चिताः। ततस्तु देवता सर्वाः कार्तिकेय इति ब्रुवन्। पुत्रस्त्रैलोक्यविख्यातो भविष्यति न संशयः। तेषां तद्वचनं श्रुत्वा स्कन्नं गर्भपरिस्रवे स्नापयन् परया लक्ष्म्या दीप्यमानं यथानलं। स्कन्द इत्यब्रुवन् देवा स्कन्नं गर्भपरिस्रवात्। कार्तिकेयं महाभागं काकुत्स्थज्वलनोपमम् प्रादुर्भूतं ततः क्षीरं कृत्तिकाणामनुत्तमं। षण्णां षडाननो भूत्वा जग्राहस्तनजं पयः गृहीत्वा क्षीरमेकाह्ना सुकुमारवपुस्तदा। अजयत्स्वेन वीर्येण दैत्यसैन्यगणान् विभुः सुरसेना गणपतिं ततस्तममलद्युतिम्। अभ्यषिञ्चन् सुरगणाः समेत्याग्निपुरोगमाः। एष ते राम गङ्गाया विस्तरो विहितो मया। कुमारसम्भवश्चैव धन्यः पुण्यस्तथैव च। भक्तश्च यः कार्तिकेये काकुत्स्थभुवि मानवः। आयुष्मान् पुत्रपौत्रैश्च स्कन्दसालोक्यतां व्रजेत्। इत्याश्रे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे कुमारोत्पत्तिर्नाम 37 सर्गः। आदित्य हृदयम्। जयतु जयतु सूर्यं सप्तलोकैकदीपं किरणसमितपापं क्लेशदुःखस्य नाशम् अरुणनिगमगम्यं चादि आदित्यमूर्तिं सकलभुवनवन्द्यं भास्करं तं नमामि। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रदो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः। एष देवासुरगणाल्लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः। महेन्द्रो दणदः कालो यमः सोमो ह्यपाम्पतिः। पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः। वायुर्वह्निप्रजा प्राणऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेतादिवाकरः। हरिदश्वः सहस्रार्चिः सप्त सप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः। व्योमनाथस्तमो वेदी ऋग्यजुस्सामपारगः। गणवृष्टिरपां मित्रो विन्ध्यवीतिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। येन मापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः। निशिचरपतिसंक्षयं विदित्वा सुरगणमद्य कतो वचस्त्वरेति। इति श्री आदित्यहृदयं मन्त्रं सम्पूर्णं। श्रीगुरुभ्यो नमः। हरिः ओम्। अथ नवरत्नमालिका स्तोत्रम्। हारणूपुरकिरीटकुण्डल विभूषितावयवशोभिनी कारणेशवरमौलिकोटिपरिकल्प्यमाणपदपीठिकां कालकालपणिपाशबाणधनुरङ्कुशामरुणमेखलां पालभूतिलकलोचनां मनसि भावयामि परदेवतां। गन्धसारगणसारचारुणव नागवल्लिरसवासिनीं सान्ध्यरागमधुरादराभरण सुन्दराननशुचिस्मितां मन्दरायतविलोचनाम् अमलबालचन्द्रकृतशेखरीं इन्दिरारमणसोदरीं मनसि भावयामि परदेवतां। स्मेरचारुमुखमण्डलां विमलगण्डलम्बिमणिमण्डलां हारदामपरिशोभमानकुचभारभीरुतनु मध्यमां वीरगर्वहरणूपुरां विविधकारणेशवरपीठिकां मारवैरिसहचारिणीं मनसि भावयामि परदेवतां। भूरिभारधरकुण्डलीन्द्रमणि बद्धभूवलयपीठिकां वारिराशिमणिमेकलावलयवह्निमण्डल शरीरिणीं वारिसारवहकुण्डलां गगनशेखरीं च परमात्मिकां चारुचन्द्ररविलोचनां मनसि भावयामि परदेवतां। कुण्डलत्रिविधकोणमण्डल विहारषड्दलसमुल्लसत् पुण्डरीकमुखभेदिनी च प्रचण्डभानुभासमुज्ज्वलां मण्डलेन्दुपरिवाहितामृत तरङ्गिणीमरुणरूपिणीं मण्डलान्तमणिदीपिकां मनसि भावयामि परदेवतां। वारणाननमयूरवाहमुखदाहवारणपयोदरां चारणादिसुरसुन्दरी चिकुर शेखरीकृतपदाम्बुजां कारणाधिपति पञ्चक प्रकृतिकारण प्रथममातृकां वारणान्तमुखपारणां मनसि भावयामि परदेवतां। पद्मकान्तिपदपाणिपल्लव पयोदराननसरोरुहां पद्मरागमणिमेखलावलय निविशोभितनितम्बिनीं पद्मसम्भव सदाशिवान्तमय पञ्चरत्नपदपीठिकां पद्मिनीं प्रणवरूपिणीं मनसि भावयामि परदेवताम्। आगमप्रणवपीठिकाममलवर्णमङ्गलशरीरिणीं आगमावयवशोभिनीमखिलवेदसारकृतशेखरीं मूलमन्त्रमुखमण्डलामुदितनादबिन्दुनवयौवनां मातृकां त्रिपुरसुन्दरीं मनसि भावयामि परदेवतां। कालिकातिमिरकुन्तलान्तगणभृङ्गमङ्गलविराजिनीं चूलिकाशिखरमालिकावलयमल्लिकासुरभिसौरभां वालिकामधुरगण्डमण्डलमनोहराननसरोरुहां कालिकामखिलनायिकां मनसि भावयामि परदेवतां। कालिकामखिलनायिकां मनसि भावयामि परदेवतां। नित्यमेव नियमेन जल्पतां भुक्तिमुक्तिफलदामभीष्टदां शङ्करेण रचितां सदा जपेन्नामरत्ननवरत्नमालिकां शङ्करेण रचितां सदा जपेन्नामरत्ननवरत्नमालिकां शङ्करेण रचितां सदा जपेन्नामरत्ननवरत्नमालिकाम्। इति श्रीमत्परमहंसपरिव्रजकाचार्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ नवरत्नमालिका सम्पूर्णम्। श्रीगुरुभ्यो नमः।